శ్రీ దత్తాత్రేని యొక్క ఈ గురుపాదుకాష్టకాన్ని ఎవరైతే వింటారో వారికి గురు అనుగ్రహం తప్పకుండా కలుగుతుంది దీనిని పఠించిన వారికి శత్రు రుణబాధలు గ్రహ బాధలు ఉండవు ఏ కార్యం తలపెట్టినా విజయం మీ సంతమవుతుంది భక్తితో పఠించిన వారికి

प्रातरेव हिमानसान्तर्भावये कुरुपादुकाम् नादबिन्दुकलात्मकं दशनादभेदविनोदकम् मन्त्रराजविराजितं विजमण्डलान्तर्भासितं पञ्चवर्णमखण्डमद्भुतमादिकारणमच्युतम् प्रातरेवहि मानसान्तर्भावये गुरुपादुकाम् हंसचारुमकण्डनादमनीकवर्णमरूपकं मा शब्दजालमयं चराचरजन्तुदेहनिवासिनम् चिक्रराजमनाहतोद्भवमेकवर्णमितः परम् प्रातरे वहि मानसान्तर्भावये गुरुपादुकाम् बुद्धिरूपमबुद्धिकन्त्रितैककूटनिवासिनं निश्चलं निरतप्रकाशमनेकरूपमरूपकम् पश्चिमान्तरकीलनं निजशुद्धसंयमि गोचरं प्रातरे हि मानसान्तर्पावये गुरुपादुकाम् स्थूलसूक्ष्मसकारणान्तरकीलनम् परिपालनम् विश्वतेजस प्राज्ञचेतनमन्तरात्मनिजस्थितम् सर्वकारणमीश्वरं निटलान्तराळविहारिणम् प्रातरेव हिमानसान्त भावये गुरुपादुकाम् पञ्च पञ्चहृषी कदेहमनोचतुष्कपुरस्करम् पञ्चकोशजगत्त्रयादिसमस्तधर्मविलक्षणम् पञ्चकोशसकामसद्गुणमीशब्दमचेतनम् प्रातरेवहि मानसान्तभावये गुरुपादुका पञ्चमुद्रसलक्षदर्शनभावमात्मस्वरूपिणम् विद्युदादिधगदगितफवेदशास्त्रविनोदकम् भिन्नमार्गसवर्तनं सदसद्विलासमनामयम् प्रातरेव हि मानसान्तर्भावै गुरुपादुकाम् पञ्चवर्णसुखं समस्त ऋषिविचारणकारणं चन्द्रसूर्यचितग्निमण्डलमण्डिताङ्गनं फनचिन्मयम् चित्कला परिपूर्णमान्तरचित्समाधिलक्षणम् प्रातरे वहिमानसान्त भावये गुरुपादुका तप्तकाञ्चन दिव्यमानमहनुरूपमरूपकं चन्द्रकान्तरतारकैकसमुज्ज्वलं परमस्मरं नीलनीरदमध्यसंसितविद्युदादिविभूषितम् ంత భావీ గురు నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి ఆఫర్ ప్రోడక్ట్స్ కోసం డిస్క్రిప్షన్లో ఇచ్చిన నా టెలిగ్రామ్ లింక్ని క్లిక్ చేయండి